रूप प्रातिपदिकार्थस्य व्रीहि रूप प्रातिपदिकार्थे साक्षाद अन्वयः वक्तव्यः। सच अन्वयः नामार्थ्योर अभेद संसर्ग एव इति व्युत्पत्त्या अभेदान्वयः स्यात्। एवंच द्रोणा अभिन्नः व्रीहि इति अनिष्टः शाब्दबोधः प्रसज्येत। इदानीम् अत्र इष्टस्य शाब्दबोधस्य कथं लाभः अस्मिन् पक्षे? तदा भट्टोजी दीक्षितः भड़ति चिंता नास्ति। यथा सिंहो माणवकः इत्यत्र सिंह पदात् शक्यार्थे प्रथमा विधीयते। सिंह इत्यस्य वाच्यार्थः सिंह, किंतु पद प्रयोग काले यदा अन्वय बाधः तदा सिंह पदस्य सिंह सदृशे लक्षणां विधाय सिंह सदृशा भिन्नो माणवकः इति इष्टः शाब्दबोधः संपाद्यते। तदवत् प्रकृतेपि द्रोणः व्रीहि इत्यत्र द्रोण पदार्थस्य व्रीहि पदार्थेन साकम् अभेदान्वयः न संभवति। कुतः? मेय मापकयोः भेदस्य अनुभव सिद्धत्वात्, अतः अन्वयानुपत्ति सत्वात् अत्रापि द्रोण पदस्य द्रोण परिमिते उपचारः क्रियते, लक्षणा क्रियते। एवंच अत्र द्रोण पदस्य द्रोण परिमितो अर्थः द्रोण परिमितस्य व्रीहि, अतः अत्र लक्षणया अभेदान्वयः संपाद्यते इति उत्तरं दत्तम्। मूले उक्तमासीत् द्रोणो अस्ति इत्यत्रापि एवं यदि परिमिते उपचारः यदि स्यात् तर्हि तस्मिन् तादृशः अभिप्रायस्य अत्र अन्वयानुपत्तिस्तु नास्ति। द्रोणः अस्ति इत्यत्र अन्वयानुपत्तिरस्ति न अस्तु नास्ति। अतः अत्र किमर्थं लक्षणः? यदि भवतां तथा तात्पर्ये प्रयोक्तव्यम् आसीत् द्रोण परिमितः, किन्तु द्रोणः एतावन् मात्रम् उक्तम्। यदि तात्पर्यानुपत्तिः तर्हि लक्षणा क्रियताम्। लक्षणा तु यत्र तात्पर्यं न संघटते, अन्वयः वा न संघटते, लक्षणा कर्तुं शक्यते। किन्तु द्रोणः अस्ति इत्यत्र तु अस्माभिः द्रोणाभिन्नैक कर्तृक वर्तमानकालिक सत्ता अयमेव बोधः विवक्ष्यते। सच बोधः शक्त्या एव संभवति। किमर्थं लक्षणा आश्रयणीया? यदि तथा कस्यचित् तात्पर्यं तेन तु लक्षणा आश्रयणीया एव। अवगतम्? आम् आम् आम्। प्रश्नः मध्ये कर्तुं शक्यते, अन्येपि ये सन्ति केवलं म्यूट् करोतु, अन्यथा कष्टं भवति अत्र अन्येषाम्। अग्रे अस्ति इदानीं तदेव मूले यदुक्तम् उपचारात्। उपचारात् इत्यस्य अर्थः अस्ति आरोपात्। यतोहि पाठन काले अस्माभिः बारं बारं प्रोक्तं वैयाकरणानां मते लक्षणा अतिरिक्ता वृत्तिः नास्ति, अपितु यत्र लक्षणा भवति तत्र शक्त्या एव बोधः। अर्थात् शब्दः तस्मिन् एव अर्थे प्रवर्तते यस्मिन् अर्थे स्वीयं प्रवृत्ति निमित्तं पश्यति। यथा सिंह पदं पशु विशेषे प्रवर्तते, यतः पशु विशेषे सिंह पदस्य प्रवृत्ति निमित्तं सिंहत्वम् अस्ति, अतः पशु विशेषे सिंह पदस्य अभिधया प्रवृत्तिः शक्त्या प्रवृत्तिः। किंतु माणवकेपि यदा सिंहत्वम् अस्माभिः आरोप्यते तदा प्रवृत्ति निमित्त ज्ञानं तत्र माणवकेपि जातम्। अतः माणवकेपि अर्थे सिंहपदं शक्त्या एव प्रवर्तते, न तु लक्षणया। अतः उपचारात् इत्यस्य मनमते शक्यतावच्छेदकारोपात्। यथा द्रोण इति पदं द्रोण पदस्य शक्यः द्रोणः, शक्यता द्रोणे शक्यतावच्छेदकं द्रोणत्वं, तच्च द्रोणत्वं मापक विशेषे द्रोणे वर्तते। अतएव मापक विशेषे द्रोणे द्रोण पदं प्रयुज्यते। तदेव शक्यतावच्छेदकं द्रोणत्वं मे यदि ज्ञायते बृहौ तद ज्ञानं वास्तविकं ज्ञानं भवेत्, परमात्मकं ज्ञानं भवेत्, भ्रमात्मकं वा ज्ञानं भवेत्। उभयथापि शब्दस्य प्रवृत्तिः। अतः तदेव द्रोणत्वं यदा बृहौ आरोप्यते तदा द्रोणत्व विशिष्टः इदानीं व्रीहिः। अतः प्रवृत्ति निमित्तस्य सत्वात् व्रीहि रूपे अर्थेपि
द्रोणपदस्य प्रयोगः भवति। एवञ्च द्रोणः व्रीहिः इति नीलो घट इतिवत् भवति। यथा नीलपदं घटपदम् एतत् पदद्वयम् एकमेव घटपदार्थं ब्रूते, एकं पदं नीलत्वेन घटं ब्रूते, अपरञ्च पदं घटत्वेन घटं ब्रूते, तथैव द्रोणः व्रीहि इत्यत्र एकमेव व्रीहि पदार्थं द्रोणपदं द्रोणत्वेन वक्ति, व्रीहि पदं व्रीहित्वेन वक्ति। अतः अत्र सामानाधिकरण्यम् एकार्थकत्वम् अभेदान्वयः सम्भवति। एवञ्च उपचारादित्यस्य द्रोणत्वा आरोपादित्यर्थः। अयमपि विषयः मया प्रतिपादितः। बोधः कथं भवति इति बोधस्य प्रकारद्वयम्। आरोपित द्रोणत्वद अभिन्न व्रीहि एकः प्रकारः, अथवा द्रोणाभिन्न व्रीहि अयमेव साक्षात् बोधः। आरोपित द्रोणत्वं तु पश्चात् मानस बोधः इति कस्यचित् अभिप्रायः इति पक्षद्वयमपि शास्त्रेषु निरूपितं वर्तते। तदेव वदति, पश्यतु अत्र उपचारात् द्रोणत्वारोपात् इतिवत् इति दृष्टान्तः दत्तः। यथा गौरवाहिकः इत्यत्र अभेदान्वयः भवति। गोपदार्थस्य बाहिक पदार्थेन साकं तत्र शक्त्या अभेदान्वयः न सम्भवति। यतोहि गोपदार्थः पशुविशेषः, बाहिकः मनुष्यविशेषः। तत्र पशु मनुष्ययोः अभेदान्वयः न सम्भवति इति कृत्वात्रापि गोपदस्य लक्षणा क्रियते। लक्षणानां गोपदस्य यत् शक्यतावच्छेदकं गोत्वं तच्च गोत्वं बाहिके आरोप्यते। अतः गोपदमपि बाहिकम् अर्थं ब्रूते। एवञ्च गौरवाहिकः इत्यत्र शक्यतावच्छेदकस्य गोत्वस्य आरोपात् यथा भेदान्वयः द्रोणः व्रीहि इत्यत्रापि द्रोणपदस्य यत् शक्यतावच्छेदकं द्रोणत्वं तस्य द्रोणत्वस्य व्रीहौ आरोपात् तत्र अभेदान्वयः सिद्ध्यति। अभेदान्वये क्लेशः नास्ति। अत्र यथा बाहिके गोत्वारोपः तदवत् दृष्टान्तः वर्तते। यथा गौरवाहिकः, सिंहो माडवकः इत्यादिषु स्थलेषु अस्माभिः शक्यतावच्छेदकस्य गोत्वस्य आरोपः बाहिके क्रियते, तदवत् द्रोणो व्रीहि इत्यत्रापि शक्यतावच्छेदकं यद्द्रोणत्वं तद्द्रोणत्वं व्रीहौ आरोप्यते। इतिवत् अत्र यथा बाहिके गोत्वारोपः तद्वत् वचन ग्रहण प्रत्याख्यानोपायम् आह एक इत्यादि। तत्र मूले वचन ग्रहण प्रत्याख्यानं प्रोक्तम्। मूले यथा कौमुदी अस्माभिः पठ्यते, भवद्भिः पठ्यते, तदा सूत्रस्थस्य वचन ग्रहणस्य प्रयोजनम् एकः द्वौ बहवः इत्यत्र प्रथमायाः उत्पत्ति इति अवगतम्। यदि अत्र सूत्रे वचन ग्रहणं न क्रियते तदा एकः द्वौ बहवः इत्यत्र प्रथमा न स्यात्। कारणं वर्तते, संख्या मात्रे प्रथमा इत्यस्य अर्थः भवति संख्या रूपे अर्थे प्रथमा। अत्र एवं अर्थे स्वीक्रियमाणे एकः द्वौ बहवः इत्यत्र प्रथमायाः प्राप्तिर्नास्ति। अत्र भवद्भिः सर्वैः किञ्चित् अवधेयम्। पुनरपि एकवारम् अहं किञ्चित् वदामि। अत्र बहवः विषयाः सन्ति, तथापि भवतां कृते यतोहि अस्य सूत्रस्य अन्ये जे अंशाः सन्ति ते अंशाः अस्माभिः सर्वैः मुहुः पठ्यन्ते, किन्तु वचन ग्रहण विषये महान्तः विषयाः प्रतिपादिताः सन्ति। कदाचित् अस्माभिः केवलं वचन ग्रहणम् आदाय प्रत्याख्यानं दीयते। तत्र चतुर्भिः प्रकारैः वचन ग्रहणस्य प्रत्याख्यानं मंजूषायां कृतं वर्तते। मंजूषा ग्रन्थः अपि अनभिहिते इति सूत्रभाष्यमपि अस्माभिः सर्वैः द्रष्टव्यम्। किन्तु सामान्येन अयं विषयः अस्माभिः सर्वैः अवगन्तव्यः। कः इति चेत् पश्यतु, अनभिहिते इति सूत्रम् अधिकृत्य भगवता यथा कर्मणि द्वितीया कर्तृकरणयोः तृतीया इत्यादीनि सूत्राणि प्रोक्तानि सन्ति,
तस्मिन्नेव अधिकारे प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा इदमपि सूत्रं पठितम्। अतः अनभीते इत्यस्य संबंधः अत्रापि भवति। प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे अत्र अनभीते इति आगच्छति। तदा चिंता भवति अस्मिन् सूत्रे प्रातिपदिकार्थः लिंगं परिमाणं वचनम् एतावन्ति बहूनि पदानि सन्ति। तैः पदैः ते ते अर्थाः उपस्थापिताः भवन्ति। तेषु अर्थेषु कुत्र अनभीते इत्यस्य संबंधः? प्रातिपदिकार्थे लिंगे वा अनभीते इत्यस्य संबंधः वक्तुमेव न शक्यते। यतोहि अनभीते प्रातिपदिकार्थे प्रथमा इत्युच्यमाने अनभीते इति प्रातिपदिकार्थे इत्यस्य विशेषणं भवति। यथा नीलो घटः इत्यत्र घट पदार्थस्य तत्र नील पदार्थः विशेषणम्। कर्मणि द्वितीया इत्यत्र यदा अनभीते इति आयाति तदा अनभीते इति कर्मणि इत्यस्य विशेषणम्। तद्वत् प्रकृतेपि अनभीते प्रातिपदिकार्थे प्रथमा इत्युच्यमाने अनभीत पदार्थस्य विशेषणत्वं प्रतीयते। विशेषणं भवति प्रातिपदिकार्थस्य। विशेषणं कदा सार्थकं भवता ज्ञायते? संभव व्यभिचाराभ्यां स्याद् विशेषणम् अर्थवत्। अर्थात संभवः व्यभिचारः इमौ द्वावपि यत्र भवतः तत्रैव विशेषणस्य सार्थक्यम्। यथा नीलो घटः घटे नैल्यमपि भवति, पाकानन्तरं नैल्यस्य अभावः रक्तत्वं भवति। अतः घटे नैल्यम् अस्ति क्वचित्, क्वचित् नैल्यं नास्ति। अतः नीलः इति विशेषणं तत्र दातुं शक्यते। प्रातिपदिकार्थः अनभीतः इति विशेषणं दातुमेव न शक्यते। अभिधानं च तिङ्कृत् तद्धित समासैः, तत्र तिङ्कृत् तद्धित समासैः चतुर्भिः अथवा चतुर्णां मध्ये केनापि प्रातिपदिकार्थस्य अभिधानमेव नास्ति। प्रातिपदिकार्थः सर्वदा अनभीतः एव भवति। अतः तत्र अनभीत इति विशेषणम् अनर्थकमेव। अनभीतः इति विशेषणं प्रातिपदिकार्थे दातुं न शक्यते। संभव तत्र संभवः अस्ति, व्यभिचारः नास्ति। अर्थात तत्र अनभीतत्वमेव भवति, कदापि अभीतत्वं न भवति। अस्यां चिन्तायां जातायां अस्माभिः अवश्यं वक्तव्यम्। अत्र सूत्रे संख्या विधिः आगच्छति। अर्थात द्वैक्योर्द्विवचनैकवचने बहुसु बहुवचनम् इत्यनयोः सूत्रयोः अत्र मेलनं भवति। मेलने सति एवं अर्थः जायते प्रातिपदिकार्थ गतैकत्व विवक्षायां। प्रातिपदिकार्थ गतैकत्वे प्रथमाया एकवचने। अर्थात अनभीते इत्यस्य संबंधः नैव प्रातिपदिकार्थे अपितु संख्या विधिना लब्ध संख्यायाम् अनभीत इति विशेषणं भवति। एवंच प्रातिपदिकार्थ गता संख्या यत्र अनभीता तत्रैव प्रथमायाः एकवचनम् एवं अर्थः क्रियते। एवं अर्थे क्रियमाणे अत्र किं भवति? एकः द्वौ बहवः इत्यत्र इदानीं प्रथमा न प्राप्नोति। यतोहि अत्र एकत्वं द्वित्वं बहुत्वं प्रकृत्या एव प्रोक्तमस्ति। अथवा तत्र अभिधानमस्ति, तिङादिभिः अभिधानमस्ति इति कृत्वा एक द्वि बहु शब्देभ्यः तत्र प्रथमायाः एकवचनं द्विवचनं बहुवचनं न प्राप्नोति इति कृत्वा अप्राप्तायां विभक्तौ पुनः विभक्ति प्रसाधनाय सूत्रे वचन ग्रहणं कृतम् इति सामान्येन प्रोक्तमासीत्। अर्थात अत्र प्रकृति भागेन एकत्वस्य द्वित्वस्य बहुत्वस्य उक्तत्वम् अस्ति इति कृत्वा तत्र प्रकृत्या एव अभिधानात्
तत्र प्रथमायाः एकवचनं द्विवचनं बहुवचनं न प्राप्नोति इति कृत्वा वचनग्रहणं कर्तव्यम्। अस्य अभिप्रायद्वयं प्रकटितम्। एकस्तावत् अनभिहिताधिकारः इत्यस्य सम्बन्धः इति उक्तमेव, अथवा यदा अनभिहिते इत्यस्य प्रत्याख्यानम् अस्ति, यदा अनभिहिताधिकारः नास्ति तदापि अत्र उक्तार्थानाम् अप्रयोगः इति न्यायः वर्तते। अतः याम एकत्व संख्यां द्वित्व संख्यां बहुत्व संख्यां वक्तुं वा अत्र प्रथमायाः एकवचनं द्विवचनं बहुवचनानि इष्यन्ते, तत् एकत्वं द्वित्वं बहुत्वं वा प्रकृतिभागेनैव उक्तम्। अतः प्रकृतिभागेन संख्यायाः उक्तत्वात् उक्तार्थानाम् अप्रयोगः इति न्यायेन तत्र एकवचन द्विवचन बहुवचनानि नैव प्राप्नुवन्ति। अतः उक्तार्थानाम् अप्रयोगः इति न्यायस्य अनित्यत्वं विज्ञाप्य तेभ्यः एक द्वि बहुभ्यः शब्देभ्यः प्रथमा साधनाय सूत्रे वचनग्रहणं भगवता पाणिनिना कृतम् इति प्रतिपादितम्। इदानीं वदति भो तथा मास्तु। यदि सूत्रे वचनग्रहणं नास्ति तदापि प्रथमा भवितुमर्हति। कुतः? प्रत्ययः परश्च इत्यत्र यथा ज्ञापितं न केवला प्रकृतिः प्रयोक्तव्या न हि केवलोऽपि प्रत्ययः। अनेन न्यायेन केवलायाः एकादि प्रकृतेः प्रयोगाभावात् तत्र पदत्व संपादनाय साधुत्वार्थिका विभक्तिः अत्र भवति। एवञ्च यद् वचनग्रहणस्य कार्यं तत्कार्यं न केवला प्रकृतिः प्रयोक्तव्या इत्यनेनैव अत्र भवितुमर्हति। अतः वचनग्रहणस्यापि अत्र आवश्यकता नास्ति। तदा शंका होती भो पद साधुत्वार्थिका यदि विभक्तिः तर्हि एक शब्दात् यथा सु भवति तथैव द्विशब्दात् सु भवेत्, अथवा द्विशब्दात् जस् भवेत्, बहुशब्दात् औ भवेत्। वचन विपर्ययः कथं न भवति? तदा एकः न्यायः प्रोक्तः, अनन्वितार्थक विभक्ति कल्पनापेक्षया अनुवादक विभक्ति कल्पनम न्याय्यम्। यदि द्विशब्दात् अस्माभिः जस् विभक्तिरानीयते तदा जस् विभक्तिः बहुत्वं वक्ति, प्रकृतिस्तावत् द्वित्व विशिष्टम अर्थम वक्ति। द्वित्व विशिष्टे बहुत्वस्य अन्वयः भवितुं नार्हति। अतः अनन्वितार्थकः अत्र औ प्रत्ययः भवति। प्रत्ययानाञ्च एष स्वभावः प्रकृत्यर्थान्वित स्वार्थबोधकत्वम्। अतः अत्र प्रत्ययार्थस्य बहुत्वस्य प्रकृत्यर्थे द्वित्व विशिष्टे अन्वयः न संभवति। अतः अनन्वितार्थक विभक्ति कल्पनापेक्षया अनुवादक विभक्ति कल्पनम न्याय्यम्। अनेन न्यायेन प्रकृतिः यां संख्यां ब्रूते तां संख्यां तत्र वक्तुं विभक्तिः औ एव आगच्छति, अन्या विभक्तिर्न भवति। तस्याः संख्यायाः अनुवदने अनुवादकरणे औ विभक्तेरेव सामर्थ्यं न तु जस् विभक्ते सामर्थ्यम्। अतः अनेन न्यायेन द्विशब्दात् औ विभक्तिः, बहुशब्दात् जस् विभक्तिः, एक शब्दात् सुविभक्तिः एवञ्च वचनग्रहणमपि न कार्यम् इति इदानीं वदति शब्दरत्ने। अयञ्च न्यायः अनन्वितार्थक विभक्ति कल्पनापेक्षया अनुवादक विभक्ति कल्पनमिति न्यायः यथा न्यास पक्षेपि आवश्यकः। यदा वचनग्रहणमस्ति तदापि वचन व्यवस्थार्थम् अयं न्यायः आवश्यकः। यदा वचनग्रहणं नास्ति न केवला प्रकृतिः प्रयोक्तव्या इति न्यायेन प्रथमा सिद्धि, तदापि वचन व्यवस्थार्थम् अयं न्यायः आवश्यकः इति वदति इदानीम्। अत्र अस्ति, पठतु। अत्र यथाबाहिक वचनग्रहण प्रत्याख्यानोपायमाः एक इत्यादि एतत् सर्वम् अनभिहिते इति सूत्रभाष्ये स्पष्टम्।
अर्थात वचन ग्रहणम कथम आवश्यकम एक द्वि बहु शब्देभ्यः कथम न प्रथमा प्राप्नोति तत्र प्रथमा साधनाय वचन ग्रहणं कथम आवश्यकम एतत् सर्वम् अनभीते इति सूत्रे भाष्ये प्रतिपादितं वर्तते। अनभीते इति सूत्रे भाष्ये स्पष्टं न्याय्यत्वात् इदञ्च यथा न्यासेपि आवश्यकम्। इदञ्च अर्थात अनन्वितार्थक विभक्ति कल्पनापेक्षा अनुवादक विभक्ति कल्पनम इदं वचनम यथा न्यास पक्षेपि आवश्यकम् अन्यथा तत्र वचन व्यवस्था न स्यात्। वचन व्यवस्थार्थम उभय पक्षे यदा वचन ग्रहणम अस्ति यदा च वचन ग्रहणम नास्ति उभयथापि अस्य न्यायस्य आवश्यकता वर्तते। एतत् अनभीते इति सूत्रे भाष्ये स्पष्टं न्याय्यत्वात् इदञ्च यथा न्यासेपि आवश्यकम् अन्यथा एकादिषु वचन विपर्यो दुर्वारः स्यात् इति भावः ज्ञापकेन। अब इदानीं मुख्य विषयः आरभ्यते। यह विषयः सर्वेषां कृते अत्यन्तम् उपयोगी। भवन्तः जानन्त्येव प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा इति सूत्रे मात्र ग्रहणं भगवता पाणिनिना कृतं वर्तते। अर्थात प्रातिपदिकार्थ मात्रस्य यत्र बोधः अपेक्षते तत्रैव प्रथमा। प्रातिपदिकार्थापेक्षया केवलं लिंगस्य बोधः तत्रापि प्रथमा। प्रातिपदिकार्थापेक्षया लिंगापेक्षया यत्र परिमाण मात्रस्य बोधः तत्र प्रथमा। ततः अधिकस्य ये बीच में कौन बोल रहे हैं भाई? हेलो विजेंद्र जी, हेलो। हाँ, ततो अधिकस्य। हाँ, कोई बोल रहा था बीच में। हाँ, बंद कर दिया गुरुजी, वो देख लेता हूँ, बंद कर देता हूँ। हाँ, ततो अधिकस्य कर्मादि रूपस्य अर्थस्य यदा बोधः इष्यते तदा प्रथमा न भवति तदा तु द्वितीयादि विभक्तिः एवं अत्र स्थितिः वर्तते। पुनरेकवारम् अहं वदामि यत्र प्रातिपदिकार्थ मात्रस्य बोधः तत्र प्रथमा भवेत् तदतिरिक्तस्य लिंग मात्रस्य बोधः तत्रापि प्रथमा तदतिरिक्तस्य परिमाण मात्रस्य बोधः तत्रापि प्रथमा तदधिकस्य कर्मादि रूपस्य अर्थस्य बोधः यदा विवक्ष्यते तदा प्रथमा न भवेत् इत्येतदर्थं भगवता पाणिनिना सूत्रे मात्र ग्रहणं कृतम्। अर्थात प्रातिपदिकार्थे एव प्रथमा तदतिरिक्ते कर्मादौ विवक्षिते प्रथमायाः व्यावृत्त्यर्थं सूत्रे मात्र पदस्य ग्रहणं भगवता पाणिनिना कृतं वर्तते। किन्तु अत्र उच्यते यदि प्रातिपदिकार्थातिरिक्ते अर्थेपि प्रथमा स्यात् तर्हि प्रातिपदिकार्थातिरिक्ते संबोधने अर्थेपि अनेनैव प्रथमायाः सिद्धौ संबोधने चेति सूत्रं व्यर्थं भवति। तच्च व्यर्थं सद् ज्ञापयति प्रातिपदिकार्थाधिक्ये प्रथमा चेत् तर्हि संबोधनाधिक्येव न तु कर्माद्याधिक्ये। अतः संबोधने चेति सूत्रं ज्ञापकं भवति। अर्थात प्रातिपदिकार्थाधिक्ये प्रथमा चेत् तर्हि संबोधनाधिक्ये न तु कर्माद्याधिक्ये। अतः अनेन ज्ञापकेन कर्माद्याधिक्ये प्रथमायाः अप्राप्तौ तद्व्यावृत्त्यर्थं सूत्रे यद् मात्र ग्रहणं कृतं तद् मात्र ग्रहणमपि व्यर्थम् इति मूले प्रोक्तम् आसीत्। बैठी जी, बैठी। हाँ गुरुदेव, समझ में आई बात? हाँ हाँ, बिल्कुल बिल्कुल। अर्थात अत्र प्रातिपदिकार्थाधिक्ये प्रथमा चेत् तर्हि संबोधनाधिक्येपि अनेनैव प्रथमा सिद्धा। पुनः संबोधने अर्थे प्रथमा विधानाय संबोधने चेति सूत्रं यत् कृतं तद् व्यर्थं सद् ज्ञापकं भवति, ज्ञापयति। प्रातिपदिकार्थाधिक्ये प्रथमा चेत् तर्हि संबोधनाधिक्येव न तु कर्माद्याधिक्ये। अतः कर्माद्याधिक्ये
संबोधने चेति ज्ञापके नैव प्रथमाया अप्रवृत्तौ तत्र प्रथमाया व्यावृत्ते कृतं सूत्रे मात्र ग्रहणमपि व्यर्थम इति मूले प्रोक्तम आसीत्। अवगतः अयं विषयः? आम्। इदानीं तदुपरि चर्चा क्रियते। भवतां समेषाम् इदं ज्ञानं भवेत्, पाणिनेः मतं भाष्यकारस्य च मतं। भाष्यकारः संपूर्णेऽपि कारके अर्थ नियमम् अंगीकरोति, भगवान पाणिनिः प्रत्यय नियमम् अंगीकरोति। कश्चन पृच्छति भगवतः पाणिनेः इत्यत्र किं गमत्यं? प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा इति सूत्रे मात्र ग्रहणमेव। मात्र ग्रहणं संबोधने च इत्यादि सूत्रकरणम् इदमेव ज्ञापकम् अस्ति यत् भगवतः पाणिनेः प्रत्यय नियमः वर्तते। यदा अस्माभिः अर्थ नियमः अंगीक्रियते भाष्यकार मतानुसारेण तदा तु मात्र ग्रहणं, लिंग ग्रहणं, वचन ग्रहणं अथ च पुनः संबोधने च सूत्रम एतत् सर्वं व्यर्थमेव इति विषयः भवद्भिः स्मर्यते। विजेंद्र जी आवाज नहीं आ रही है। हेलो प्रमोद विजेंद्र जी आवाज नहीं आ रही है। हाँ विजेंद्र जी आप चेक करिए, एक मिनट, आ रही है सबकी आवाज आ रही है। आवाज आ रही है। आ रही है गुरु जी की तो आ रही है, आ रही है गुरु जी आवाज। नेटवर्क है। आपका नहीं होगा शायद। हाँ गोविंद पौडेल जी, भगवतः पाणिनेः प्रत्यय नियमः। आवाज नहीं आ रही है। वो आपके नेट में गड़बड़ी है, माइक सेट करना पड़ेगा उनको गुरु जी। हाँ आप म्यूट कर दिए होंगे वो। हाँ तो अयं विषयः भवद्भिः अवगन्तव्यः। भगवतः पाणिनेः प्रत्यय नियमः भाष्यकारस्य अर्थ नियमः, भगवतः पाणिनेः प्रत्यय नियमः इत्यत्र गमकम् अस्ति प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे इत्यत्र मात्र ग्रहणम्। भगवतः पाणिनेः मात्र ग्रहणं कर्तव्यं भवति प्रत्यय नियमे। यदा तु अर्थ नियमः अंगीक्रियते, भाष्यकारस्य मतम् अंगीक्रियते तदा तु सूत्रे मात्र ग्रहणं, संबोधने च लिंगादि ग्रहणम् एतत् सर्वं व्यर्थम् इति सद्यः एव अग्रे प्रतिपादयिष्यते। अवगतः सामान्येन? इदानीम् अग्रे चलामः। एकः विषयः भैरव मिश्रेण प्रोक्तः वर्तते। पश्यतु, अत्र ज्ञापकेन मात्र ग्रहणं प्रत्याख्यातम्। यदि प्रातिपदिकार्थाधिक्ये कर्मादौ प्रथमा स्यात् तदा संबोधनाधिक्येपि प्रथमायाः सिद्धौ संबोधने च इति सूत्रं व्यर्थम्, तच्च व्यर्थं सत् ज्ञापकम् इत्युक्तम्। यत् प्रातिपदिकार्थाधिक्ये प्रथमा तर्हि संबोधनाधिक्येव, एवं स्थितिः वर्तते। भैरव मिश्रेण एका शंका कृता, सा टीका मम पार्श्वे अत्र नास्ति, एकं मोबाइल मध्ये किञ्चित् अस्ति, तेनैव अहं पाठयामि। तत्र गोविंद महोदयः, गोविंद पौडेलः मेरे पास है गुरुजी, भैरवी मेरे पास है। हाँ वो पढ़ दीजिएगा, दो पंक्ति, अभी विषय बता रहा हूं मैं। तत्र भैरव मिश्रेण एका शंका कृता, संबोधने चेति सूत्रं व्यर्थं स्यात् तदा ज्ञापकत्वं वक्तुं शक्यते, तस्य वैयर्थमेव नास्ति। कुतः? संबोधने चेति सूत्रं यदा क्रियते तदेव संबोधन पदं सामंत्रितम् इत्यत्र अनुवर्तते। संबोधने या प्रथमा तदन्तम् आमंत्रितं भवति। यदि संबोधने चेति सूत्रमेव नास्ति तर्हि संबोधने या प्रथमा तदन्तस्य आमंत्रित संज्ञा कथं वक्तुं शक्यते। अतः संबोधने चेति सूत्रं व्यर्थम् इति वक्तुं न शक्यते। संबोधने चेति सूत्रस्य संबोधनाधिक्ये केवलं
प्रथमा विधानं फलं किन्तु संबोधते किं फलं यदा संबोधने चेति सूत्रं तदा संबोधने इति पदं तत्र अनुवर्तते संबोधने या प्रथमा तदन्तम् आमन्त्रितं भवति आमन्त्रित संज्ञा यदा भवति तदा व्रजानि देवदत्त इत्यादिषु आमन्त्रितस्य च इत्यादिभिः सूत्रैः स्वरः अनुदातादि स्वरः सिद्ध्यति अतः संबोधने इति सूत्रस्य यदि वैयर्थमेव नास्ति तदा ज्ञापकत्वं कथम् इति काचित् शंका भैरव मिश्रेण कृता शंकांच विधाय समाधानंच दत्तं वर्तते। एक बार भैरवी टीका बोल दीजिए वदतु। अर्थे प्रथमा इति प्रथमा संबोधनाधिक्येपि भविष्यति इति तस्य सूत्रस्य वैयर्थ्यं तस्य च ज्ञापकत्वम् इत्यर्थः। न च तेन सूत्रेण अवगतम्। अर्थे प्रथमा इत्यस्य अर्थाधिक्ये यदि प्रथमा भवति संबोधनेऽपि सिद्ध्यति अतः सूत्रमिदं व्यर्थं सत् ज्ञापकं भवति। अग्रे न च तेन सूत्रेण प्रथमायां सामन्त्रितम् इत्यामन्त्रित संज्ञा भवति तस्य सूत्रस्य अभावे उद्देश्यतावच्छेदक रूप अपरिचयात् कथं तन्निर्वाहः इति वाच्यम्। अवगतम्। इदानीम् आमन्त्रित संज्ञा या वर्तते सा संज्ञा विधेया तद उद्देश्यं किं प्रथमा कीदृशी प्रथमा संबोधने या प्रथमा अतः प्रथमायां विशेषणम् अस्ति संबोधनम् अर्थात उद्देश्यस्य विशेषणम् अस्ति संबोधनम्। अवगतं सर्वैः। तर्हि यद् यद् विशेषणं भवति उद्देश्ये तत्सर्वम् उद्देश्यतावच्छेदकम्। अवगतम्। इदानीं यदि उद्देश्यतावच्छेदक रूपेण उद्देश्यस्य ज्ञानं नास्ति तर्हि आमन्त्रित संज्ञाया विधानं कर्तुमेव न शक्यते। अतः तत्र आमन्त्रित संज्ञायाम् उद्देश्यतावच्छेदक रूपेण उद्देश्यस्य ज्ञानाय संबोधने चैति सूत्रम् आवश्यकम्। यदि आवश्यकं व्यर्थमेव नास्ति यदि व्यर्थं नास्ति कथं ज्ञापकं भवितुमर्हति। अवगतम्। एवं सति संबोधनत्वावच्छिन्न प्रथमानिष्ठ उद्देश्यता निरूपिता संबोधनत्वावच्छिन्न संबोधन अत्र उद्देश्यतावच्छेदकं संबोधनं न संबोधनत्वं तु उद्देश्यतावच्छेदकतावच्छेदकम्। तर्हि संबोधनावच्छिन्न प्रथमा निरूपिता विधेयता आमन्त्रित संज्ञायाम्। तर्हि उद्देश्यतावच्छेदकावच्छिन्नस्य उद्देश्यस्य ज्ञानम् इदानीं नास्ति चेत् आमन्त्रित संज्ञाया विधानं कर्तुमेव न शक्यते। तदर्थं संबोधने चेति सूत्रम् आवश्यकं तस्य वैयर्थ्यमेव नास्ति कुतः ज्ञापकत्वम् इति प्रश्नः। पठतु अग्रे। उद्देश्यतावच्छेदक रूप अपरिचयात् कथं तन्निर्वाहः इति वाच्यं। संबोधने आमन्त्रितम् इत्योगयोगः कार्यः तदा वदति किं वदति। हेलो संबोधने आमन्त्रितम् इत्येकयोगः कार्यः प्रथमा इत्यस्य अनुवृत्तिश्च। अवगतम्। इदानीं वदति संबोधने आमन्त्रितम् इति एकयोगः वदति। इदानीम् एवमस्ति तत्र पुस्तके किमस्ति। आम् संबोधने आमन्त्रितम् इत्येकयोगः कार्यः। इदानीं सूत्रं भवति संबोधने इति सूत्रं नास्ति किमस्ति संबोधने आमन्त्रितम् एवं एकं सूत्रं क्रियते। अवगतम्। तत्रैव प्रथमायाः अनुवृत्तिर्भवति। किं भवति। प्रथमायाः हेलो एवञ्च अनुवृत्तिः क्रियते। एवञ्च संबोधने या प्रथमा तदन्तम् आमन्त्रितम् इत्येवं रूपेण तत्र अर्थः क्रियते। तदा च आमन्त्रित संज्ञा सिद्ध्यति। पुनः अग्रे किमस्ति। संबोधने या प्रथमा तदन्तम् आमन्त्रितम् इत्यर्थः। महासंज्ञाकरणेन प्रत्ययग्रहणेऽपि तदन्त विधिः। इदानीं वदति यदि संबोधने आमन्त्रितम् इति क्रियते प्रथमा इति अनुवर्तते तर्हि संबोधने या प्रथमा प्रथमायाः आमन्त्रित संज्ञा स्यात्। सिद्धान्ते कस्य आमन्त्रित संज्ञा भवति प्रथमायाः भवति प्रथमान्तस्य वा भवति। प्रथमान्तस्य।
प्रथमान्तस्य कथं प्रथमान्तस्य स्यात् यद्यपि परिभाषा वर्तते प्रत्यय ग्रहणे तदन्ताग्राह्या किंतु तन्निषेधिका परिभाषा अस्ति संज्ञा विधौ प्रत्यय ग्रहणे तदंत ग्रहणं नास्ति तदा कथम अत्र तदंत विधि स्यात् तदा उच्यते संबोधने इति अन्वर्थ संज्ञा वर्तते तत्र संबोधने अर्थे केवलं प्रथमा न भवति अपितु प्रथमान्तं पदं भवति इति कृत्वा तत्र तदंत विधिना तत्र संबोधने या प्रथमा तदन्तस्य आमंत्रित संज्ञा इत्यर्थो लभ्यते। अग्रे एवं च योग विभागो व्यर्थः इति तत्सामर्थ्येन ज्ञापकत्वम् इत्यर्थः। एवं च यह योग विभागः तृप्तः स योग विभागः व्यर्थः भवति कः अर्थात किं कृतं तेन पश्यतु एक बारं पुनः वदतु भैरवी टीका नावलोक्यते अस्माभिः किं कृतं तत्र एक बारं सर्वं वदतु आहत्य शुरुआत से। हाँ अर्थे मूले संबोधने च इति अर्थे प्रथमा इति प्रथमा संबोधनाधिक्ये संबोधनाधिक्येपि भविष्यति इति तस्य सूत्रस्य वैयर्थ्यं तस्य ज्ञापकत्वम् इत्यर्थः। न च तेन सूत्रेण प्रथमायां सामन्त्रितमित्यामन्त्रितसंज्ञा भवति तस्य सूत्रस्य अभावे उद्देश्यतावच्छेदक रूपा परिचयात् कथं तन्निर्वाहः इति वाच्यम्। संबोधने आमन्त्रितम् इत्येकयोगः कार्यः प्रथमा इत्यस्य अनुवृत्तिश्च संबोधने या प्रथमा तदन्तम् आमन्त्रितम् इत्यर्थः। महासंज्ञाकरणेन प्रत्ययग्रहणेऽपि तदन्त विधिः। एवं च योग विभागः व्यर्थः इति तत्सामर्थ्येन ज्ञापकत्वम्। अवगतम् अवगतम् इदानीं पहले सूत्र वैयर्थ्यम् उक्त्वा अधुना सूत्र योग विभाग वैयर्थ्यम्। अर्थात संबोधने चैति एकं सूत्रम् और पुनः सामंत्रितम् इति द्वितीयं सूत्रम् एवं योगद्वय करणं व्यर्थम् तत्र एकेनैव योगेन निर्वाहः भवति सच योगः स्यात् संबोधने आमन्त्रितम्। अवगतम् सर्वे पश्यन्तु इदानीं प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा तत्सूत्रं तु अस्ति स्वस्थाने द्वितीयं सूत्रं भवति संबोधने चैति तृतीयं सूत्रं भवति सामन्त्रितम्। इदानीं सा वदति संबोधने चैति पृथक् योगकरणं मास्तु तत्र सामन्त्रितम् इत्यस्य स्थाने संबोधने आमन्त्रितम् इत्येक एव योगः स्यात्। अत्रैव प्रथमायाः अनुवृत्तिर्भवति अर्थः भवति संबोधने या प्रथमा तदन्तम् आमन्त्रितम् तत्र एकेनैव योगेन अर्थद्वयस्य लाभः संबोधने अर्थे प्रथमायाः लाभः पुनः तदन्तस्य आमन्त्रित संज्ञा एवं च एकेनैव योगेन कार्यनिर्वाहे पृथक् योगकरणं संबोधने चैति पृथक् सूत्रकरणं व्यर्थं तच्च व्यर्थं सद् ज्ञापयति। किं ज्ञापयति अर्थाधिक्ये प्रथमा चेत्र ही संबोधनाधिक्येव अतः अनेनैव ज्ञापकेन कर्माद्यर्थे प्रथमायाः अभाव सिद्धौ तत्र प्रथमा व्यावृत्त्यर्थं सूत्रे यद मात्र ग्रहणं कृतं तद व्यर्थमेव। एवं अत्र स्थिति अवगतं सर्वैः। हेलो हाँ गुरुदेव बिल्कुल। हाँ अयं विषयः नूतनः अस्ति अतएव भवतां दृष्टौ भवेत् इति कृत्वा मया स्थापितः। इदानीं पश्यतु किञ्चित् अवश्यं पठनीयं द्रष्टव्यम्। इदानीं किमस्ति कर्माद्यर्थे प्रथमायाः व्यावृत्तिर्भवेत् इति कृत्वा भगवान् पाणिनिः सूत्रे मात्र ग्रहणं करोति। व्याख्याकारः किं वदति मात्र ग्रहणं मास्तु संबोधने च इति सूत्रं ज्ञापकम् अस्ति। पश्यतु अत्र कर्माद्यर्थे अर्थात प्रातिपदिकार्थापेक्षया यत्र कर्माद्यर्थः प्रतीयते तत्र प्रथमायाः व्यावृत्त्यर्थं मात्रग्रहणं क्रियताम्। मात्रग्रहणाभावे संबोधने चैति सूत्रस्य ज्ञापकत्वम् अंगीकृतम्। इयमत्र स्थितिः वर्तते। सर्वैः अवश्यं श्रोतव्यम्। मात्रग्रहणं यदा अस्ति तदापि तत्र कर्माद्यर्थे प्रथमायाः व्यावृत्तिः। यदा मात्रग्रहणं नास्ति
तदा संबोधने चेति सूत्रस्य ज्ञापकत्वम् अंगीकृतम्। इदानीं शंकाकारः अन्यामेव शंकां करोति। स वदति भो प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा इति सूत्रे मात्र ग्रहणमपि मास्तु, संबोधने चेति सूत्रस्य ज्ञापकत्वमपि मास्तु, अतः मात्र ग्रहणं विना संबोधने चेति सूत्रस्य ज्ञापकत्वञ्च विनापि कर्माद्यार्थे प्रथमायाः व्यावृत्तिः भवितुमर्हति, तर्हि संबोधने चेति सूत्रस्य ज्ञापकत्वम् अनावश्यकमेव इति शंका कर्तुराशयः। इदानीं बैथी महोदय। हाँ गुरुदेव, समझ रहा हूँ। अवगतः विषयः। हाँ। अत्र प्रातिपदिकार्थापेक्षया यत्र कर्माद्यर्थः प्रतीयते तत्र प्रथमायाः व्यावृत्तये मात्र ग्रहणं कर्तव्यम्। मात्र ग्रहणाभावे वा किं कर्तव्यम्? संबोधने चेति सूत्रस्य ज्ञापकत्वम् अंगीकार्यम्। इदानीं शंका कर्तुः अयम् अभिप्रायः मात्र ग्रहणमपि मास्तु, संबोधने चेति सूत्रस्य ज्ञापकत्वमपि मास्तु, उभाभ्यां विनापि यदि कर्माद्यार्थे प्रथमायाः व्यावृत्तिः सिद्ध्यति तदा संबोधने चेति सूत्रस्य ज्ञापकत्वम् अनावश्यकम्। तदा सिद्धान्ती पृच्छति कथमिदं सिद्ध्यति भो? तदा वदति पश्यतु कर्मणि द्वितीया इति सूत्रं वर्तते। अत्र भवता मात्र ग्रहणं कृतं वा? नैव कृतं। किंचित ज्ञापकम् अनुसृतं किं? नैव ज्ञापकत्वस्य अनुसरणं कृतं। तथापि नियम स्वभावात् यतो हि कर्मणि द्वितीया कर्तृकरणयोः तृतीया इमानि सर्वाणि सूत्राणि नियम सूत्राणि इति अस्माभिः ज्ञायते। अतः कर्मणि द्वितीया इत्यत्र नियम बलात् एवकारस्य लाभः भवति। एवञ्च कर्मणि द्वितीया इत्यस्य अर्थः भवति कर्मण्येव द्वितीया एवं भवति। तथैव प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे वचने प्रथमा इति उच्यमानेपि मात्र ग्रहणाभावेपि प्रातिपदिकार्थे एव प्रथमा एवं एवकारस्य लाभः भवति। यदि भवति मात्र पदं विनैव यदि एवार्थस्य लाभः तेनैव अन्येषु अर्थेषु प्रथमायाः व्यावृत्तिः संभवति। यथा कर्मणि द्वितीया इत्यत्र नियमेन कर्मण्येव द्वितीया इत्यर्थकरणेन यत्र कर्मत्वं नास्ति तत्र द्वितीयायाः व्यावृत्तिः भवति। तथैव प्रकृतेऽपि नियमस्वभावात् एवकारस्य लाभः। पुनः अत्र सूत्रे मात्र ग्रहणं किमर्थं? संबोधने चेति सूत्रस्य ज्ञापकत्वं किमर्थम्? एतद्द्वयमपि अनर्थकमेव इति शंका कर्तुरभिप्रायः। तां शंकाम् इदानीं करोति। अवगतं सर्वैः? इदं बस वही कर्मणि द्वितीया कर्तृकरणयोः तृतीया में मात्र ग्रहणं विनापि अर्थ व्यावृत्तिः यथा तद्वदेव अत्रापि नियम स्वभावादेव मात्र ग्रहणं विनैव सोऽपि अर्थ सिद्ध्यति। अतः मात्र ग्रहणम् अथवा मात्र ग्रहणाभावे ज्ञापकत्वम् एतद्द्वयमपि अनर्थकम् इति शंका कर्तुरभिप्रायः। तदा स वदति भो कर्मण्येव द्वितीया अयं नियमः प्रत्यय नियमः। अस्मिन् प्रत्यय नियमे अंगीक्रियमाणे तत्र किं भवति? कर्मण्येव द्वितीया इत्यनेन नियमेन कर्मत्वाभाव समानाधिकरणस्य अर्थान्तरस्य व्यावृत्तिः न तु कर्मत्व समानाधिकरणस्य अर्थान्तरस्य व्यावृत्तिः। अस्मिन् अयं भवति कर्मत्व सत्ता यत्र अस्ति तत्र द्वितीया भवति, कर्मत्व सत्वं यत्र नास्ति तत्र द्वितीया नास्ति। कर्मत्वेन साकं कः कः अन्यः वर्तते इति द्वितीया न पश्यति। कर्मत्वम् अस्ति इति पर्याप्तम्, अन्यः अपि अस्ति चेत् तदापि द्वितीया भवितुम् अर्हति। पश्यतु स्थितिद्वयम्। हरिं भजति
इत्यत्र केवलं कर्मत्वम्, कर्मत्वस्य स्थिति अतः द्वितीया प्रवर्तते। पुनः तत्र देवदत्तेन कृतम्। हेलो हेलो जी कौन बोल रहे हैं? हेलो किंचित कह वदति मध्ये। हेलो जी गुरु जी आप बोलिए, कोई नहीं है, ये तो आते रहते हैं। हाँ, हरिं भजति इत्यत्र पश्यतु कर्मत्वम् अस्ति, अर्थान्तरं नास्ति, तत्र द्वितीया भवति। देवदत्ताय इदं देहि, देवदत्ताय इत्यत्र कर्मत्वं नास्ति, संप्रदानत्वम् अस्ति, अतः द्वितीया न भवति। गाम दोग्धी पयः गोपदार्थे कर्मत्वमपि अस्ति, अवधित्वम् अस्ति, अपादानत्वम् अस्ति, अर्थात कर्मत्व शक्ति ही अपादानत्व शक्ति उभे शक्ति अत्र वर्तेते। अतः कर्मत्व समानाधिकरणस्य अर्थांतरस्य अपादानत्वस्य सत्वेपि अत्र द्वितीया प्रवर्तते। तथैव ब्रजं गाम औरुणद्धि, ब्रज पदार्थे कर्मत्व शक्तिरपि अस्ति, अधिकरणत्व शक्तिरपि अस्ति। अतः कर्मत्व समानाधिकरणस्य अधिकरणत्व रूपस्य अर्थस्य सत्वेपि तत्र द्वितीया प्रवर्तते। मतलब इतना जान लीजिए, कर्मडेव द्वितीया इस नियम में कर्मत्व का रहना जरूरी है। कर्मत्व से इतर कौन है इससे द्वितीया को मतलब नहीं। द्वितीया वहां होगी जहां कर्मत्व है, जहां कर्मत्व नहीं है वहां द्वितीया नहीं होगी, सीधी सी बात है। लेकिन कर्मत्व के साथ साथ जितने भी अर्थ रह सकते हैं रहे, उससे द्वितीया को परहेज नहीं है। माने कर्मत्व समानाधिकरणस्य अर्थांतरस्य व्यावृत्ति ही अत्र नियमेन न भवति, प्रत्यय नियम पक्षे। ठीक है। तथैव प्रातिपदिकार्थे एव प्रथमा इति नियमः स्यात्, तदा अनेनापि नियमेन प्रातिपदिकार्था भाव समानाधिकरणस्य अर्थांतरस्य व्यावृत्तिः प्रातिपदिकार्थ समानाधिकरणस्य कर्मादि रूपस्य अर्थस्य व्यावृत्तिर्न स्यात्। एवंच यत्र प्रातिपदिकार्थः तत्समानाधिकरणं कर्मत्वादिकमस्ति तत्रापि प्रथमा स्यात्। अतः अत्र नियमस्य किंचित फलमेव न भवति। प्रातिपदिकार्थः न व्यभिचरति कुत्रापि। तर्हि नियमस्य किंचित व्यावर्तमेव न भवति। अतः एवं अत्रापि नियमः स्यात्, अतएव अत्र मात्र ग्रहणं कृतम्, नियम व्यावर्त्यं किंचित् नास्ति। हेलो आम् श्रूयते। एकं क्षणम्। हेलो आम् श्रूयते। ऐसा है, एक मेरे मिस्त्री आ गए हैं, काम जो चल रहा है, तो मैं आज यही छोड़ता हूँ, कल आगे पढ़ेंगे इसमें। ठीक है। अयम विषय महान अस्ति। ठीक है, धन्यवाद। प्रणाम गुरुजी। चरण स्पर्श। प्रणाम। प्रणमामि आचार्यः। नमामि। हेलो जी, हेलो। विजेंद्र कुमार महाभागाः। जी जी बताइए। कस्मिन् ग्रुपे लाइव प्रचलति इदानीम्? अरे ग्रुपे नास्ति, कारणं वर्तते, तस्मात् अहं मम फेसबुक पेज मध्ये अस्ति। भवतां नाम तत् पेजस्य नाम स्वकीयं किम् आमुखं बटन संख्या ददातु।
आम् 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 अहं लिङ्क् प्रेषयामि। आम् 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 अस्तु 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 मम मम संख्या मम दूरभाष संख्या वर्तते 8285375470। हलो आचार्यः पुनरच्युतम् आचार्यः 8283 8285 85 37 37 5470। तत्रापि अस्ति 5470 यत्र वयं प्रौढमनोरमाः कारक प्रकरणे एक भित्तिपत्रिका निर्माणम् अकरोत् आम् आम् तत्रापि अस्ति मम दूरभाष संख्या। अस्तु धन्यवादः आचार्य धन्यवादः।